पश्यतु सर्वेषामपि अर्थानाम् अर्थानि अर्थाः अनन्तरं तेषां प्रवृत्ति एतस्य निबन्धनं नाम एतस्य निबन्धनं नाम शब्दाः शब्दाः निबन्धनं निबन्धनं नाम बोधकः इत्यर्थः बोधकाः इत्यर्थः अर्थानां तेषां प्रवृत्तीनां बोधकः शब्दः शब्देन विना कुत्रापि व्यवहारः न भवति इति आशयः अत्र पश्यतु अत्र किमस्ति निबन्धनमिति एकं भवति एकवचने प्रयोगः शब्दाः इति बहुवचने प्रयोगः तत् कथं भवति इति पश्यतु तत्र वस्तुतः शब्दाः इति बहुवचनं करणीयं चेत् निबन्धनानि अथवा तत्र तथा करणीयं भवति परन्तु तथा नास्ति तत्र तथा नास्ति तत् निबन्धनम् इत्युक्ते एकवचने प्रयोगः अस्ति निबन्धनम् इति एकवचने प्रयोगः किमर्थम् एकवचने प्रयोगः इति तद् वस्तुतः शब्दाः भिन्नाः इव भवन्ति परन्तु तस्य बोधकत्वं नाम तद् एकमेव अस्ति इति बोधयितुं भवन्तः जानन्ति यदा वेदाः प्रमाणम् इति एकः प्रयोगः अस्ति वेदाः प्रमाणम् इति प्रयोगः अस्ति वेदाः इति बहुवचनप्रयोगः प्रमाणमिति एकवचनप्रयोगः किमर्थम् एवं वदति इत्युक्ते वेदाः सन्ति बहवः परन्तु प्रमाणम् एकमेव अस्ति तर्हि वेदाः प्रमाणम् इव अत्रापि आचार्यस्य प्रयोगं पश्यतु शब्दाः निबन्धनम् इति एकवचनं शब्दाः एव निबन्धनम् इति तत्र आचार्यस्य प्रयोगः तर्हि तत्र एवं तेन कारणेन किं भवति तत्र शब्दानां प्रयोगेण किं भवति इत्युक्ते भौतिकवस्तूनां ज्ञानं भवति यदि शब्दस्य ज्ञानं न भवति चेत् भौतिकवस्तूनाम् एतत् न भवति कुत्रचित् अर्थात् विवक्षा अवगमनाय कस्यचित् विवक्षायाः अवगमनाय सैलेंट करोतु म्यूट करोतु प्रशांति ममैव ध्वनिः आयाति ममैव ध्वनिः आयाति अस्तु किं भवति इत्युक्ते तत्र विवक्षायाः अवगमनाय किं भवति वस्तु विवक्षायाः अवगमनाय शब्दावबोधः आवश्यकः पश्यतु वस्तु नास्ति चेदपि शब्दः भवति भवन्तः जानन्ति एतद् अङ्गीकरोति वा न वा अहं न जानामि यदि वस्तु नास्ति चेत् कथं शब्दः भवति भवति वा तथा वस्तु नास्ति परन्तु तस्य शब्दः यः वस्तु नास्ति प्रपञ्चे तथापि तस्य कृते शब्दः भवति कथं भवति तदेव वस्तु भौतिकवस्तुनः ज्ञानं वस्तुतः किं भवति शब्दः भौतिकवस्तुनः ज्ञानं प्रदास्यति यदि भौतिकवस्तु नास्ति चेदपि शब्दः तस्य ज्ञानं प्रदास्यति उदाहरणम् अहं वदामि वन्ध्यापुत्रः भवति वा वन्ध्यापुत्रः न भवति वन्ध्याय पुत्रः भवति चेत् कथं वन्ध्या भवति वन्ध्या अस्ति चेत् कथं पुत्रः भवति परन्तु वन्ध्यापुत्रः इति प्रयोगः अस्ति नैयायिकाः यत्र अत्यन्ताभावः इत्यस्य कृते अत्यन्ताभावस्य विकरणस्य कृते तत्र एकं श्लोकम् उच्चार्यते नैयायिकैः किं तत्र किं वदन्ति येष वन्ध्यासुतो याति खपुष्पकृतशेखरः कूर्मक्षीरचये स्नातः शशशृङ्गधनुर्धरः सुन्दरस्य एकस्य पुरुषस्य वर्णनं करोति कः सः एषः वन्ध्यापुत्रः गच्छति तद्भवति वा अस्ति वा वन्ध्यापुत्रः नास्ति भौतिकवस्तु वन्ध्यापुत्रः नास्ति अनन्तरं समाप्तं नास्ति सः किं वदति खपुष्पकृतशेखरः आकाशकुसुमेन शिरः अलङ्कृतमस्ति तस्य आकाशकुसुमं नाम अस्ति वा किमपि खपुष्पं नास्ति पुनः किमस्ति कूर्मक्षीरचये स्नातः प्रातःकाले स्नानं कृतवान् अस्ति कुत्र स्नानं कृतवान् कूर्मक्षीरे कूर्मः तस्य क्षीरे दुग्धे अहं स्नानं कृतवान् तथा नास्ति एव कूर्मक्षीरचये स्नातः पुनः
चतुर्थं शशशृङ्गधनुर्धरः शशः शशः नाम राबिट् तस्य शृङ्गः तस्य सीङ्ग् तेन किं कृतं धनुः कृतं बाण धनुः कृतवान् अस्ति सः तर्हि तस्य धनुः केन निर्मितं शशशृङ्गेन निर्मितम् इति तर्हि शशशृङ्गः कूर्मक्षीरं खपुष्पं पुनः किमस्ति वन्ध्यासुतः एतानि वस्तूनि लोके न सन्ति एव परन्तु भौतिक वस्तु नास्ति चेदपि शब्दः अस्ति तस्य अर्थावबोधः अपि भवति तर्हि तस्य आशयः शब्दद्वारा एव किं भवति अर्थप्रवृत्तितत्त्वानां निबन्धनम् इति अर्थात् भौतिक लोके शब्दः नास्ति चेत् व्यवहारः नास्ति सर्वविधव्यवहारः कुत्र आधारितमस्ति शब्दे आधारितमस्ति तद्विना अग्रे गन्तुं वयं न शक्नुमः इति अर्थप्रवृत्तितत्त्वानाम् इति सूक्ष्मरूपेण सूक्ष्मतया अर्थावगमनाय किम् आवश्यकमिति अर्थबोधाय शब्दा एव निबन्धनं कारणम् इत्यर्थः शब्दा एव अर्थप्रवृत्तितत्त्वानां शब्दाः एव साधुशब्दाः एव निबन्धनम् इति कारणम् इत्यर्थः द्वितीया पंक्ति शब्दानां तत्त्वावबोधः व्याकरणादृते नास्ति शब्दानां साधुशब्दानां तत्त्वावबोधः नाम स्वरूपज्ञानम् इत्यर्थः तत्त्वावबोधो नाम स्वरूपज्ञानम् इत्यर्थः स्वरूपज्ञानं व्याकरणादृते व्याकरणात् व्याकरणेन विना नास्ति न प्राप्नोति इत्यर्थः व्याकरणेन विना शब्दानाम् अर्थावबोधः न भवति इत्याशयः तदेव तत्त्वावबोधः तत्त्वं नाम अवैकल्यं वैकल्येन विना साधुत्वं तत्त्वशब्दस्य भिन्न भिन्न अर्थाः के अर्थाः अवैकल्यं साधुत्वं पुनः किं वक्तुं शक्नुमः यथार्थ बोधकत्वं पश्यतु अत्र किमस्ति तत्त्वं नाम किमस्ति अत्र दत्तमस्ति तत्त्वं नाम किमस्ति इति वदति तत्र तत्त्वावबोधः तत्त्वं नाम अवैकल्यं साधुत्वं यथार्थबोधकत्वं वा तस्य अवबोधः निश्चयः इति उक्तम् तस्मिन् विषये तत्र आचार्यः वदति पश्यतु तत्त्वावबोधः भवति तत्त्वावबोधस्य कथंचित् अर्थबोधः तु भवति अहम् आदौ एव उक्तवान् अर्थबोधः भवति अर्थबोधः न भवति यदा कस्यचित् बालकस्य यदा किं वदति भवन्तः ब्रैबिङ्ग् वा अथवा अहं न वदामि केषाञ्चन वर्णानाम् उच्चारणं कर्तुं न शक्नुवन्ति किञ्चित् चा इति वदति चेत् ता इति बहिरागच्छति यदा ता इति वक्तव्यं चेत् पा इति बहिरागच्छति तादृश प्रयोगे शब्दानाम् उच्चारणे दोषाः भवन्ति परन्तु ते कथयन्ति चेत् वयं सः किं कथयति इति वयम् अवगन्तुं शक्नुमः परन्तु ते शब्दाः साधुशब्दाः वा न ते साधुशब्दाः न भवति तदेव वदति एकस्य साधुशब्दस्य अनेके असाधुशब्दाः अपि भवन्ति यदा उदाहरणं गौः इति एकः साधुशब्दः तस्य गावी गोणी गोपातलिका इत्यादि बहवः असाधुशब्दाः अपि सन्ति गो इति साधुशब्दः गावी गोणी गोपातलिका इत्यादि असाधुशब्दाः अपि सन्ति गावी इति शब्दादपि गोणी इति शब्दादपि गोपातलिका इति शब्दादपि गौः इत्यर्थः अवगम्यते नावगम्यते इति नास्ति अर्थः तु अवगम्यते तथापि तस्य किं नास्ति साधुत्वं नास्ति इत्यर्थः
तेन किं भवति अर्थावगमः सम्यक् न भवति तत्र असन्देहः इत्यत्र महाभाष्ये एकम् उदाहरणम् उक्तमस्ति यज्ञे यज्ञेषु कश्चन नियमः अस्ति तत्र एवमस्ति स्थूलपृषदीम् अग्निम् अग्निवारुणीम् अनड्वाहीम् आलभेत इति एकम् उदाहरणं किमस्ति स्थूलपृषदीम् अग्निवारुणीम् अनड्वाहीम् आलभेत तत्र एक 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 गाय गौः तस्य बलिः करणीया यागे परन्तु सर्व गाय न चलति कोऽपि वा धेनुः तत्र न चलति तस्य कृते एक लक्षणम् उक्तं किं लक्षणम् उक्तं तत्र लक्षणम् उक्तं स्थूलपृषदीम् इति इदानीं पृषति स्थूलपृषति इत्यस्य सन्देहः भवति द्विधा तस्य समासः भवति स्थूला च पृषती च अनड्वाहि स्थूला च पृषती च स्थूलपृषती इति एकः विग्रहः एकः समासः स्थूला च पृषती च इति एकः समासः अपरं तु स्थूलानि पृषन्ति यस्याः सा इति बहुव्रीहि एकः तु कर्मधारयः स्थूलानि पृषती च अर्थात् स्थूलानि पृषती च इति स्थूलपृषति स्थूलानि पृषन्ति यस्याः सा पृषन्ति इत्युक्ते मार्किंग यदा धेनूनां शरीरे एवं भिन्न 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 किञ्चित् रौण्ड् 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 डिज़ैन् भवति खलु तद् वस्तुतः पृषति इत्युच्यते तर्हि स्थूलानि अनन्तरं पृषति अर्थात् गाय स्थूलापि भवतु तस्य उपरि मार्किंग अपि भवतु स्पृशति अपि भवतु इति एकः अर्थः कर्मधारय समासः भवति स्थूलानि च पृषति इति स्थूलपृषति अपरः बहुव्रीहि समासः यस्याः शरीरे स्थूलानि पृषति अर्थात् बृहदाकार मार्किंग भवति बृहदाकारस्य मार्किंग भवति तादृशधेनुः इति अर्थः भवति तर्हि बहुव्रीहि अस्ति तत्र तर्हि कथं यस्य व्याकरणज्ञानं नास्ति सः एतादृशवाक्यस्य विवरणं कथं कर्तुं शक्नोति स्थूलपृषदी इत्यस्य स्वरभेदानुसारं तत्र भेदः तत्र कथमस्ति स्वरज्ञानं यस्य अस्ति सः एव अवगन्तुं शक्नोति तस्य अर्थः कः इति अर्थात् तस्य किं भवति पूर्वपदप्रकृतिस्वरः भवति चेत् किं भवति बहुव्रीहि भवति पूर्वपदप्रकृतिस्वरः भवति चेत् बहुव्रीहि भवति अन्तोदात्तः भवति चेत् तत्पुरुषः भवति तत्र स्थूलानि च पृषति इति तत्पुरुषः स्थूलानि पृषन्ति यस्याः सा इति बहुव्रीहि तर्हि स्थूलपृषति इति शब्दं श्रुत्वा तस्य उच्चारणात् पूर्वपदप्रकृतिस्वरो वा अन्तोदात्तो वा इति कः अवगन्तुं शक्नोति तत्त्वावबोधः शब्दानां न हि व्याकरणादृते इति तर्हि तत्त्व स्थूलपृषति अनड्वाहि इति अर्थः ज्ञातः परन्तु तस्य सूक्ष्मं तत्त्वं कः अवगच्छति अर्थात् अत्र तत्पुरुषसमासः वा भवति बहुव्रीहिसमासः वा भवतु तत्पुरुषसमासः भवति चेत् गाय का रूप अलग हो जाता है यदि बहुव्रीहिसमासः भवति चेत् धेनोः चित्रं भिन्नं भवति एकं तु किं भवति या गौ स्थूलापि भवति तत्र उपरि मार्किंग अपि भवति अपरं बहुव्रीहि मध्ये किं भवति तस्य धेनुकृशापि चलति चिन्ता नास्ति परन्तु तस्य उपरि मार्किंग भवति तानि स्थूलानि भवेयुः अर्थे महान् भेदः जातः तर्हि अर्थभेदेन किं भवति तत्र भवतां लाभेऽपि तत्र यत्किमपि उद्दिश्य भवन्तः यागादिकं कुर्वन्ति तर्हि तस्य लाभः न भवेत् तेन असन्देहः इति विषयः असन्देहः इत्युक्ते तत्त्वावबोधः इत्यर्थः तत्त्वावबोध साधुत्वस्य अवगमनाय तत्त्वस्य अवबोधाय तत्त्वं नाम अवैकल्यं साधुत्वं यथार्थार्थबोधकत्वं वा तस्य अवबोधः नाम निश्चयः
अवबोधः इत्युक्ते कः अर्थः? निश्चयः, तत्त्वस्य अवबोधः, तत्त्वस्य निश्चयः, साधुत्वस्य निश्चयः, यदार्थबोधकत्वस्य निश्चयः कथं भवति? व्याकरणेनैव भवति, व्याकरणादृते न इति एतस्याः कारिकायाः आशयः। अत्र असन्देहरूपं प्रयोजनम् आचार्यः प्रतिपादितवान् इत्यर्थः। असन्देहः इति व्याकरणे प्रयुक्तस्य तस्य एतत् प्रतिपादितवान् इत्यर्थः। तर्हि एवं तस्य अर्थावबोधशब्दानां नास्ति व्याकरणादृते इति। तत्र इदानीं क्लियर् अभवत् अस्माकं किं किम् उक्तम् अत्र। पुनरपि एकवारं तत्र पश्यतु भवन्तः। तत्र एतस्य अन्वयः अर्थप्रवृत्तितत्त्वानां शब्दाः एव निबन्धनं, शब्दानां तत्त्वावबोधः व्याकरणात् ऋते नास्ति इति स्पष्टम् अभवत्। अर्थः स्पष्टः अभवत्। अर्थप्रवृत्तितत्त्वानाम्, अर्थप्रवृत्ति वयं जानीमः, अर्थः नाम घटपटादयः, प्रवृत्ति नाम जलाहरणादिकं क्रिया, तस्य एतयोः द्वयोः अपि आधारः, सर्वव्यवहाराणाम् आधारः शब्दः, कारणं शब्दः। शब्दानां तर्हि शब्दः व्यवहारकारणं, तर्हि शब्दानाम् अवगमनं तु तत्त्वावबोधः तु आवश्यकः एव। यदि व्यवहारकारणं शब्दः अस्ति चेत् तस्य तत्त्वावबोधः आवश्यकः। तत्त्वावबोधं विना व्यवहारं कर्तुं वयं न शक्नुमः। तेन कारणेन तत्त्वावबोधः अनिवार्यः। तर्हि तत्त्वावबोधः, शब्दानां तत्त्वावबोधः व्याकरणादृते नास्ति इत्यर्थः। व्याकरणं विना, व्याकरणेन विना न भवति इति एतस्याः कारिकायाः आशयः। एकवारं वयं पठामः कारिकाम्। भवन्तः अपि वदन्तु। अर्थप्रवृत्तितत्त्वानां शब्दा एव निबन्धनं, तत्त्वावबोधः शब्दानां नास्ति व्याकरणादृते। तर्हि एतावदुक्त्वा आचार्यः किञ्चित् आरम्भं कुर्मः। वयं किञ्चित् सामान्यविवरणं करिष्यामि, विशदं विवरणम् अग्रिमकारिका अस्ति। इदानीं व्याकरणस्य महाभाष्य उक्तं प्रयोजनानि उक्त्वा किं करोति अग्रे? तदेवं व्याकरणस्य महाभाष्योक्तप्रयोजनानि उक्त्वा अपवर्गसम्पादनरूपं तदुक्तं मुख्यं प्रयोजनमाह। सर्वेषामपि दर्शनानां लक्ष्यं किमस्ति? सर्वेषामपि दर्शनानां लक्ष्यं किमस्ति? मोक्षः, परमपुरुषार्थसम्पादनम् इति अस्ति। परमपुरुषार्थो नाम मोक्षः। सत्यं खलु? परमपुरुषार्थः नाम मोक्षः। कथं? तदेव वयं जानीमः। तत्र एवमस्ति खलु? तत्र किमस्ति? तत्र तुरीयः इति वदति खलु मोक्षः इति। तत्र मोक्षस्य कृते एव तत्र सर्वेषामपि प्रवृत्तिः अस्ति। एव अपवर्गः इत्युच्यते। अपवर्गः नाम मोक्षः। तर्हि व्याकरणस्य अपवर्गसम्पादनरूपं प्रयोजनम्, अपवर्गसम्पादनरूपं प्रयोजनम् इति। अपवर्गस्य विषये अपवर्गः नाम मोक्षः इत्यर्थः। मोक्षसम्पादनरूपं प्रयोजनं, मुख्यं प्रयोजनम् अग्रिमकारिकाद्वारा आचार्यः तत्र प्रतिपादयति। तत्र कारिका अस्ति, श्लोकः अस्ति, किमस्ति? पठामः वयमेकवारम्।